अस्तु मान्यः मङ्गलाचरणं कुर्मः। ॐ विश्वानि देव सवितर्दुरितानि परासुव यद्भद्रं तन्न आसुव वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम् श्रौत्रार्हन्ति जणैर्मुण्यैर्महर्षिभिर्हृदिवं तोष्टुयमानोऽप्यमनो विभुर्विजयतेतराम् पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। नमः पाणिनिकाध्यायनपतञ्जलिभ्यः शब्दविद्यासम्प्रदायकृदृभ्यो नमः ऋषिभ्यो मुनिभ्यो गुरुभ्यश्च नमो नमः। नमः सर्वेभ्यः भवद्भ्यः श्रोतृभ्यः मान्यः। अस्माभिः गते पाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं तावत् वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य पूर्वकृदन्तप्रकरणं पठन्तः स्मः। प्रकरणस्यास्य सप्तपञ्चाशः पाठः अस्माकं क्रमे तत्र प्रवृत्तः। तत्र कृदन्तप्रकरणे आ, तत्र पठितानि यानि सूत्राणि तत्र प्रकरणानुरोधेन पठितानि तत्र सन्दर्भानुरोधेन पठितानि प्रकृते च प्रकरणानुरोधेन ग्रन्थकारेण स्मृतानि तानि अस्माभिः एकवारं पुनः स्मृतानि। तेषाम् उदाहरणानि च दृष्टानि। यथा तत्र स्पृशोनुदुके क्विन् इति अ, अनुदक अ, उपपदे नाम उदकभिन्ने उपपदे सुबन्ते तत्र स्पृशधातोः क्विन् प्रत्ययः भवति। सूत्रस्य अर्थः षड्लिङ्गप्रकरणे पठितः आसीत्। तस्य घृतस्पृक् घृतं स्पृशति इति घृतस्पृक् इति अ, तत्र उदाहरणम् अस्माभिः साधितमासीत्। किञ्च कर्मणीति निवृत्तं नाम कर्मण्यनित्यतः कर्मणीति पदस्य यदनुवर्तनं भवति तस्य तु अत्र निवृत्तिः जाता इति। ततः मन्त्रेण स्पृशति इति मन्त्रस्पृक् इति अस्माभिः अन्यदपि अत्र उदाहरणं साधितं करणे उपपदे सति। तदनन्तरं ऋत्विगदद्रिगसृगदिग्घोषणिगञ्च यजिकृञ्चाञ्च इति सूत्रमपि स्मृतम्। इदं पूर्वं व्याख्यातमिति ग्रन्थकारेण स्वयमेव उक्तं। ऋत्विक् इत्यादीनि उदाहरणानि पूर्वं तत्र चर्चितानि सन्ति ग्रन्थे। ततश्च तत्र त्यदादिषु दृशोनालोचने कञ्च इति सूत्रम् अपि तत्र पूर्वं पठितं। तस्य अत्र स्मरणं कृतं। त्यदादिषु उपपदेषु सत्सु तत्र अनालोचनार्थे गम्यमाने दृशधातोः कन् अपि च क्विन् इति प्रत्ययद्वयं भवति इति सूत्रस्य अर्थः पूर्वं पठितः सः स्मृतः। समानान्ययोश्चेति वाच्यम् इति वार्तिकमपि अत्र पठितं। नाम समानशब्दे अन्यशब्दे उपपदे अपि त्यदादिषु इत्यादि सूत्रद्वारा यदुक्तं तद्भवति। कन्नपि च क्विन् सदृक् सदृशः क्विनः पक्षे सदृक् कनः पक्षे सदृशः एवमेव अन्य उपपदे क्विनः पक्षे अन्यादृक् कनः पक्षे अन्यादृशः एवं पठितं। किञ्च क्सः इति प्रत्ययः अपि भवति। क्सोऽपि वाच्यः एवञ्च क्विन् कन् क्सः इति प्रत्ययद्वयमत्र फलितं भवति एतद्वार्तिकद्वारा। अतः क्सप्रत्ययपक्षे त्यदादिषु उपपदेषु तादृक्षः इत्यादीनि रूपाणि भवन्ति। समान अन्य इति उपपदयोः सदृक्षः अन्यादृक्षः इत्यादीनि उदाहरणानि तत्र भवन्ति। एतावान् विषयः अस्माभिः गते पाठे पठितः। पूर्वं पठितानि च सूत्राणि प्रकृते स्मृतानि मान्यः। अ, इदानीं वयं तत्र अग्रिमं सूत्रं पठामः। मन्ये गते पाठे चर्चितांशाः भवतां स्पष्टाः स्युः। तथापि यदि कश्चन प्रश्नः काचित् जिज्ञासा अवश्यं प्रष्टुं शक्यते। तावता वयम् अग्रे गच्छामः। तत्र फलकं तु दृश्यते खलु इदं भवद्भिः।
आं महोदय दृश्यते। समीचीनम्। इदानीम् अग्रिमं सूत्रं वर्तते, तद्वयं पठामः। सत्सु द्विषद्रुह दुह युजविदभिदच्छिदज्जिनी राजामुपसर्गेऽपि क्विपु इति अस्ति। पश्यन्तु, अत्र सत् नाम एतत् धातवः सन्ति। सत् धातुः अस्ति, सु धातुः अस्ति, द्विष अस्ति, द्रुह दुह युज विद धिद छिद जि जये अर्थान् अपि सर्वान् पश्यामः यदा तदुदाहरणमग्रे आगमिष्यति। नि णीयप्रापणे भवति राजृ दीप्तौ इति अस्ति। तर्हि प्रथमं पदम् अत्र भवति सत्सु द्विषद्रुह दुह युज विद भिदच्छिदज्ञीराजाम् षष्ठीविभक्तेः बहुवचनान्तमिदं तत्र पदं भवति। उपसर्गे सप्तम्यन्तं भवति अपि अव्ययं भवति क्विपु इति प्रथमान्तं प्रथमाविभक्तेः एकवचनान्तम् इदं भवति। अत्र मान्यः या षष्ठी अस्ति, का षष्ठी? षष्ठ्यन्तं षष्ठी बहुवचनान्तम् उक्तं खलु। सत्सु द्विषद्रुह दुह युज विदभिदच्छिदजिनि राज इति जकारान्तस्य षष्ठी बहुवचनं राजाम्। सत्सु द्विषद्रुह दुह युज विदभिदच्छिदजिनि राजाम् एवं षष्ठी बहुवचनान्तं भवति। एषा षष्ठी पञ्चम्यर्थे प्रयुक्ता वर्तते व्यत्ययेन, नाम व्यत्ययं पुरस्कृत्य। तत्र व्यत्ययः विशेषेण अस्माभिः अग्रे पठिष्यते। अतः तत्र अ, एतादृशः च विचारः पूर्वमपि अस्माकम् असकृतप्रवृत्तः वर्तते। नाम काचित् विभक्तिः कस्मिंश्चित् अन्यस्मिन् अर्थे प्रयुक्ता भवति। अतः अत्रापि या षष्ठी विभक्तिः अस्ति सा षष्ठी षष्ठीस्थाने योगा अथवा यः अर्थः तत्र सम्बन्धः इत्यादिकं भवति, इत्यादिः यः अर्थः भवति सः अत्र नास्ति। पञ्चम्यर्थे एषा षष्ठी अस्ति। पञ्चम्यर्थः यदि उपस्थितः तर्हि तस्मादित्युत्तरस्य इत्यपि अत्र उपस्थितं भवति। नाम तत्र सत्सु दुष इत्यादिभ्यः तत्र एते इत्यादिभ्यः पराः, इत्यादिभ्यः परः, नाम एतेभ्यः धातुभ्यः परः क्विप् प्रत्ययः विधीयते। परः नाम एतेभ्यः धातुभ्यः दक्षिणतः, दक्षिणदिशि अथवा परदिशि। परशब्दः अपि दिग्वाचकत्वं भजते, अतः दिग्योगपञ्चमी एषा भवति। अस्तु, नाम या तस्मादित्युत्तरस्य इत्यनेन नियम्यते। कुतः? प्रत्ययः परश्च इति अधिकारस्य उक्तत्वात्। अस्तु, अत एव सूत्रार्थः आगतः। पश्यन्तु, एभ्यः परः इति अध्याहार्यः भवति। एभ्यः परः क्विप्। किमर्थम् अध्याहार्यः भवति? यतः प्रत्ययः परश्च इति अधिकारद्वयं यत् तृतीयाध्यायारम्भे आरब्धं तत् नाम आपञ्चमाध्याय परिसमाप्ति समाप्तेः भवति। अस्तु, तर्हि अ, सत् सदादयः ये धातवः सूत्रे पठिताः सन्ति तेभ्यः क्विप् इति प्रत्ययः भवति। उपसर्गे सति असति च, नाम उपसर्गः तत्र धातोः पूर्वम् उपयुज्येत अथवा न उपयुज्येत। असति इति अर्थः अपि ग्रहणेन लभ्यते, नाम उपसर्गे सत्यपि अथवा उपसर्गराहित्ये अपि। अपि च सुप्युपपदे उपपदमत्र सुबन्तम् अपेक्षितम्। कर्मोपपदमेव अपेक्षितमिति नास्ति, तन्निवृत्तम् इति गते पाठे अस्माभिः श्रुतम् आसीत्। एषः सूत्रार्थः मन्ये अवगतः स्यात्। इतोपि स्पष्टता तत्र उदाहरणेषु भविष्यति मान्यः। तत्र आ, सत् प्रथमः धातुः अस्ति। सत् सद् सद् द वस्तुतः षद् इति भवति सः धातुः। षद्लु विशरणगत्यवसाधनेषु इति षोपदेशः
लिदित् च भवति सः धातुः। लकारस्य तु उपदेशजननासिक इत्यनेन इति संज्ञा भवति। धात्वादेः शस्सः इत्यनेन शकारस्य स्थाने सकारः च भवति। अतः दिवि सीदति इति विग्रहः अत्र क्रियते। नाम स्वर्गे यः तिष्ठति सः द्युसत् भवति। तर्हि दिवि सीदति इति विग्रहे दिव इति उपपदे सप्तम्यन्ते दिव इति उपपदे दिवज्ञि सद् धातु नाम षड्लु धातोः सद् इति अवशिष्यते खलु। सद् धातोः सत्सु द्विषद् द्रुह दुह युज विरुद्धिरच्चिदजिनीराजामुपसर्गेऽपि क्विप् इत्यनेन सूत्रेण क्विप् इति प्रत्ययः भवति। क्विप् सर्वलोपी प्रत्ययः भवति। पकारस्य इति संज्ञा हलन्त्यमित्यनेन ककारस्य इति संज्ञा लशक्वतद्धिते इत्यनेन इकारः तु उच्चारणार्थः अवशिष्टः अपृक्तः वकारः तस्य वेरपृक्तस्य इत्यनेन लोपः भवति। किमपि न अवशिष्यते परन्तु तस्य अर्थः तु अवशिष्यते। अर्थः प्रकृते क्विपः कः कर्ता यतः कर्तरी कृत् इति यतः कृत् प्रत्ययः एषः अस्ति कर्तृर्थे एषः क्विप् विहितः वर्तते। अतः दिवि सीदति नाम दिवि द्युलोके स्वर्गलोके गतिं करोति यः सः अथवा या कापि पुल्लिङ्ग नाम पुल्लिङ्गे अपि रूपाणि अत्र भवितुमर्हन्ति स्त्रीलिङ्गे अपि नपुंसकलिङ्गे अपि तर्हि द्युसत् इति रूपं सिद्धं भवति। मन्ये एतदुदाहरणं स्पष्टं स्यात्। इदानीं सद् धातोः एव तत्र उदाहरणान्तरं प्रस्तूयते उपनिषत्। आं वंशीजी वदतु। महोदय, एते एतेभ्यः परः एव तत्र विप्रत्ययविधानं भवति वा, अन्येषु न भवति वा इति सुबन्तप्रक्रियां बहुषु स्थलेषु विप्रत्ययविधानं पश्यामः। क्विपः इतोपि अस्ति अग्रे एवं वा? अस्तु अस्तु। प्रपञ्चनम् तत्र अस्माभिः एतावता क्विप् च इति सूत्रं तु न पठितमस्ति खलु। न पठितं अग्रे महोदय। आगमिष्यति। क्विपः विधानम् इतोपि अस्ति। अस्तु सद्यः अत्र एभ्यः धातुभ्यः उपसर्गे अथवा अनुपसर्गे एवं रीत्या क्विप् विशेषण उक्तः अस्ति। आगमिष्यति अग्रे क्विप् च इति सूत्रमेव अस्ति। एवम् अस्तु अस्तु। आम् परन्तु सर्वेभ्यः धातुभ्यः भवति वा क्विक् नो चेत् आमामाम् अस्ति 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 तथा अस्ति। अतः तथा? कदाचित् अग्रे आगमिष्यति एवमपि यत् क्विप् च इति स्मरामि। क्विप् च इत्यनेनैव सिद्धे अन्यविधः क्विप् प्रपञ्चनार्थः अथवा स्पष्टतार्थः तावत् नाम तेनैव सिद्धिः जायते इति स्मरामि। अग्रे अग्रे इतोपि ज्ञास्यते महते। नाम अस्तु नाम अस्तु। एतदेव क्विपः विधानमिति न अन्यत्रापि अस्ति। भवान् अत्र पश्यन्तु एकवारं दृष्टिपातं कुर्मः एव स्पष्टता भविष्यति। पश्यन्तु वयं स्मः अधुना एकषष्टं सूत्रं पठन्तः। क्विप् च अग्रेपि आगमिष्यति एकः ब्रह्मभ्रूणवृत्रेषु क्विप् बहूनि सन्ति बहुत्र सन्ति। क्वचित् कस्यचित् अपवादः अपि भवति क्वचित् विशेषविधिः अपि भवति। अतः पठिष्यामः अग्रे सन्ति इतोपि विधानानि क्विपः महोदय। अस्तु अस्तु महोदय, एकषष्टितमं वा एकषष्टं सूत्रं वा उभयथा भवति? भवति तत्र उभयता भवति खलु? विभाषा चत्वारिंशत् प्रभृतौ सर्वेषां दर्शय विभाषा चत्वारिंशत् प्रभृतौ सर्वेषां किं कथयति चत्वारिंशत् प्रभृतौ सर्वेषाम् उत्तरपदे न न एतत् नास्ति। किमस्ति तद् यदुक्तं तद् विभाषा हा सम्यक् सम्यक् अस्ति सम्यक् अस्ति। चत्वारिंशत् इतः कः त्रयस्त्रयः न अत्र नास्ति। कुत्र अस्ति पूर्ण तस्य पूर्णे डट् तस्य पूर्णे डट् अत्र स्मरामि स्म किमपि हा अत्र अस्ति खलु। हा एतदेतत् षष्ट्यादेश्चासङ्ख्या तस्य पूर्णे डट् कुत्र गतं हा एतत्तु ज्ञायते नाम एकादशः द्वादशः त्रयोदशः आर्डिनल् किम्
टेन्त् इति आर्डिनल् अस्ति वा? आर्डिनल् मध्ये एव एतदपि अस्ति विंशत्यादिभ्यस्तमण नाम विंशतितः आरभ्य तमट् विकल्पेन भवति अतः विंशतितमः आ, इत्यपि विंशः इत्यपि एवम् अस्तु अस्तु। अत्रापि सा व्यवस्था अस्ति पश्य षष्ट्यादेश्च सङ्ख्यादेः षष्ट्यादेः सङ्ख्याशब्दात् असङ्ख्यादेः परस्य डटः नित्यन्तमणागमः भवति हा सम्यक् नाम यदा षष्टितः आरभ्य सङ्ख्या सङ्ख्यादिः न भवति यथा षष्टिः सप्ततिः अशीतिः नवतिः अस्तु। शतम् एताः सङ्ख्याः सङ्ख्यादयः न सन्ति एकषष्टिः द्विषष्टिः इत्यादयः सङ्ख्याः सङ्ख्यादयः सन्ति यतः पश्यतु षष्टिः एका सङ्ख्या तस्याः अपि आदौ अन्या काचित् सङ्ख्या अस्ति अतः तत्र विकल्पेन भवति अतः मया किम् अधुना प्रयुक्तम् एकषष्टितमम् न एकषष्टम् एकषष्टम् इति उक्तं भवता। तर्हि अस्तु। अत्र पश्यतु तर्हि नाम सङ्ख्या षष्टितः आरभ्य सङ्ख्यादिः यदि सङ्ख्या वर्तते एकषष्टिः द्वाषष्टिः एकसप्ततिः द्वासप्ततिः तदा डट् तमट् विकल्पेन भवति नाम डटः पक्षे एकषष्टः तमटः पक्षे एकषष्टितमः रूपद्वयमपि सम्यक् भवति एकसप्ततः मीन्स् 71th आङ्ग्ले न जाने सम्यक् वदन्नस्मि वा 71st इति सारी वदति। 71st 72nd एवमेव वदन्ति खलु 73rd 74th 70। तत्र एकसप्ततः द्वासप्ततः त्रिसप्ततः इत्यपि वक्तुं शक्यते एकसप्ततितमः द्वासप्ततितमः त्रिसप्ततितमः इत्यपि वक्तुं शक्यते षष्टः वक्तुं न शक्यते तत्र तु षष्टितमः सप्ततः इत्यपि वक्तुं न शक्यते सप्ततितमः अतः षष्ट्यादेशः सङ्ख्यादेः इति तत्र अनुशासनं भवति भवान् तु एकषष्टम् इति सूत्रम् इति तत्र विशेषणमस्ति इति कारणतः। स्त्रीलिङ्गेषु अपि भवति हा अस्तु अस्तु स्त्रीलिङ्गे अवगतम्। एकषष्टी कारिका अस्तु अथवा अस्तु। एकषष्टितमी कारिका ए- सम्यक् धन्यवादः महोदय। अस्तु ततः उपनिषत् इति अस्ति उपसर्ग एतत्तु इदानीम् उपसर्ग रहितः प्रयोगः द्युसत् इति दर्शितः इदानीम् उपसर्गयुक्तः प्रयोगः अत्र पश्यन्तु उपनि एतद् उपसर्गद्वयम् अस्ति हम्म। तत्र उपनी उपनिषीदति अत्र ग्रन्थकारः किमपि वदेत् किमपि नोक्तवान् अस्तु भवतु हा नाम अस्य निर्वचनम् उच्यते उपनिषीदति अथवा निश्चिनोति वेदानां गूढार्थं या सा उपनिषत् भवति नाम वेदानां गूढार्थः यः वर्तते यः सामान्यैः न ज्ञायते तद् निश्चिनोति उपनिषीदति अर्थात् निश्चिनोति या सा उपनिषत् भवति शृणोति इत्युक्ते किमस्ति महोदय? नाम अयं वेदार्थः इति निश्चयः करणीयः भवति खलु सामान्यः वयं वेदार्थं न जानीमः यतः वेद वेदार्थावगमनं योगिगम्यं भवति लौकिकाः वयं ज्ञातुं न शक्नुमः कियद्वा व्याकरणं पठामः कियद्वा कियन्ति वा वेदाङ्गानि पठामः यद्यपि सर्वाणि वेदाङ्गानि यः पठेत् सः योगी एव जायते केवलं पठनं न पठित्वा आचरणे यः आनयेत् सः योगी जायते ततः परमेव सः वेदार्थम् अवगन्तुं शक्नोति मादृशः तु अस्तु शब्दस्य किञ्चित् किञ्चिदर्थः ज्ञातः बहिर्भागात् शब्दः ज्ञातः वेदाङ्गानि एवं कथयन्ति एवम् अस्ति मार्गः तावदलं न भवति वेदस्य अर्थनिर्णयाय वेदस्य अर्थनिर्णयाय योगित्वमपेक्षितं भवति यथा महापुरुषाः आदिगुरुः शङ्करः श्रीकृष्णः इत्यादयः तर्हि वयं सामान्याः कथं जानीयामः वेदे किम् अस्ति
तर्हि उपनिषदः दृष्टान्तैः बोधयति। तत्र नचिकेतसः प्रसङ्गः, यमयमीसंवादः, अथवा मैत्रेय्याः गार्ग्याः संवादाः, एवं भिन्नभिन्नदृष्टान्तैः एवं वेदः कथयति, एवं वेदस्य एषः अभिप्रायः, एषः अर्थः निश्चेतव्यः। एवं रीत्या वेदस्य गूढार्थं निश्चिनोति या, सा उपनिषद् भवति। नाम वेदव्याख्यानग्रन्थविशेषः एव उपनिषत् भवति इति। अतः एवं निर्वचनं क्रियते उपनिषत् शब्दस्य। इतोपि अन्यानि अपि निर्वचनानि भवितुम् अर्हन्ति कोशेषु, तदर्थम् अन्ये कोशाः अपि द्रष्टव्याः। सम्यक्। आम् महोदय। एवञ्च उप नि इत्येतद् उपसर्गद्वयपूर्वकात् धातुः सः एव षड्लु धातुः, सद् अवशिष्यते, क्विप् प्रत्ययः भवति, क्विपः सर्वलोपः भवति। अत्र पुनः सकारस्य षत्वं येन भवति तत् सूत्रमस्ति सदिरप्रत्ययः इति षत्वम्। अनेन षत्वं भवति, सकारस्य षकारः भवति। उपनिषत्, उपनिषदौ उपनिषदः एवं रूपाणि भवन्ति। अतः अनुपसर्गत्वेपि उपसर्गत्वेपि तत्र उदाहरणद्वयं ग्रन्थकारेण अस्माकं कृते बोधितम्। सम्यक्। आ, तत्र शब्दकल्पद्रुमकारः एवं कथयति विग्रहम् उपनिषदे, तस्य उपनिषद्यते प्राप्यते ब्रह्मविद्या अनया। भावः सः एव अस्ति, यः विग्रहः मया पूर्वमुक्तः। न, उपनिषद्यते तेन कः अर्थः स्वीकृतः, प्राप्यते। हम्म? का ब्रह्मविद्या, ब्रह्मणः या विद्या अस्ति सा, कया, यया, अनया। नाम उ- ब्रह्मविद्या प्राप्तौ उपनिषत् करणं, करणार्थे अपि क्विपं स्वीकर्तुं शक्नुमः अत्र। एवं खलु, तत् बहुलत्वात् भविष्यति। अथवा प्रापयति या, सा क्विप् कर्त्रार्थे अपि स्वीकर्तुं शक्नुमः। हम्म? वेदान्तशास्त्रमपि उच्यते किम्, उपनिषत्। वेदान्ते अपि अन्तर्भावः भवति, या या वेदानाम् अर्थस्य तत्र बोधं कारयति। सम्यक्। अग्रिमम् उदाहरणं पश्यामः तर्हि। आम् महोदय। सत्सु द्वितीयः धातुः अस्ति सु। वस्तुतः सः धातुः शून् प्राणिगर्भविमोचने इति अस्ति। प्राणिनः गर्भस्य, गर्भात् विमोचनक्रियां यां कुर्वन्ति तां क्रियां वक्तुम् एषः धातुः भवति शून् प्राणिगर्भविमोचने। ङित् ङकारस्य इति संज्ञा भवति। शोपदेशः एषोऽपि धातुः, अतः धात्वादेः शः सः इत्यनेन शकारस्य सकारादेशः भवति। अण्डसूः, तत्र अण्डानि सूते। हम्म? सूते इति नाम ङित् अस्ति खलु शूङ् धातु, अतः लट् लकारस्य उत्तमपुरुषस्य एकवचने आत्मनेपदे सूते इति रूपं भवति। अण्डानि सूते नाम अण्डानां अ, तत्र अण्डरूपाः ये गर्भाः सन्ति तेषां विमोचनं करोति। या सा अण्डसूः, तर्हि अण्ड उपपदे सु धातुः क्विप्, क्विपः सर्वलोपः भवति, ऊकारान्तः एषः शब्दः भवति, वधूशब्दस्य यथा रूपाणि भवन्ति तद्वत् अण्डसूः। कुक्कुट्यादयः भवन्ति खलु, कुक्कुटी, मयूरी, अथवा तादृश्यः पक्षिण्यः, पक्षिणः वस्तुतः पक्षिण्यः अण्डानि एव यच्छन्ति, अतः अण्डसूः ताः भवन्ति इति। एवमस्ति, मन्ये स्पष्टं स्यात्। अग्रे सुधातोः
उदाहरणान्तरं प्रसूः इति प्रकर्षेण सूते। प्रकर्षं नाम सम्यक्तया उत्तमरीत्या विना क्लेशं तत्र प्रसवकाले स्वस्थं शिशुम् अथवा सम्यक् प्रसवः यस्याः जायते सा प्रसूः भवति इति अत्र रूपसिद्धिः पूर्वदेव। प्र उपसर्गपूर्वकात् सुधातु पिपः सर्वलोपः एतदुदाहरणं सिद्धं भवति। सूत्रे अग्रिमः धातुः भवति द्विष। सत्सु द्विष। द्विष अप्रीतौ इति धातुः सः भवति इत्यर्थे। उदाहरणं साधनीं मित्रद्विट्। मित्रं द्वेष्टि नाम मित्रे द्वेषभावं यः करोति मानवस्य स्वभावः सहजः। अतः मित्र उपपदे द्विष धातुः क्विप् इति प्रत्ययः भवति। मित्र द्विष क्विपः सर्वलोपः। झलाञ्जषोन्ते इत्यनेन षकारस्य डकारः भवति मित्र द्विड्। ततः सुप्रत्ययः तु आगच्छति एव सर्वत्र पुरातन उदाहरणेषु सुप्रत्ययः आगच्छति तस्य लोपः भवति हल्ङ्याभ्यो दीर्घासु दीर्घोक्तमः इत्यनेन। प्रकृते वावसाने इत्यनेन डकारस्य विकल्पेन चर्त्वं भवति अतः मित्रद्विट् मित्रद्विड् रूपद्वयं भवति। अपरम् अस्माभिः स्वयम् ऊहया अवगन्तव्यम्। समीचीनम्। मित्रद्विट् मित्रद्विड् मित्रद्विषः मित्रद्विषः मित्रद्विषौ मित्रद्विषः इत्यादीनि रूपाणि भवन्ति। अग्रे अस्ति द्विषधातोः अन्यदुदाहरणं प्रद्विट् प्रकर्षेण द्वेष्टि। प्रकर्षम् अत्र अधिकार्थे अपि स्वीकर्तुं शक्यते सम्यक् इत्यर्थे अपि स्वीकर्तुं शक्यते प्रकृते अधिकार्थे स्वीकर्तुं शक्यते। अत्यन्तम् अत्यधिकं द्वेषं यः करोति सः प्रद्विट् इति भवति। मन्ये स्पष्टः स्यात् विषयः। अग्रिमं धातुं पश्यामः तर्हि आम्। द्रुहधातुः। तस्य उदाहरणं प्रदत्तं वर्तते मित्रधृक् इति। द्रुहधातुः भवति जिघांसार्थे। हन्तुमिच्छा जिघांसा भवति तस्मिन् अर्थे द्रुहधातुः भवति। अन्येपि अर्थाः भवितुमर्हन्ति। तर्हि मित्रं द्रुह्यति। मित्र उपपदे कर्मण्युपपदे द्रुहधातोः सत्सु दिशु द्रुह इत्यादिना क्विप् प्रत्ययः भवति। प्रकृते मित्र द्रुह हकारान्त शब्दः यदा सिद्धः भवति तदा तद् धुक् धुग् इत्यादीनि रूपाणि साधितानि आसन् खलु नैव अधुना न बहुद्वि पठितं स्यात् परन्तु षड्लिङ्गप्रकरणे साध्यन्ते हलन्त हलन्ताधिकारे साध्यन्ते। अस्तु तथा प्रक्रियां वदामि। मित्रद्रुह इति स्थिते होडः इत्यनेन हकारस्य ढत्वं प्राप्तं भवति परन्तु तत्प्रबाध्य एकं सूत्रं तत्रैव पठ्यते शब्दाधिकारे वा द्रुह तत्र द्रुह धातुः पठितः वा द्रुह मोह श्णुः श्णिः अनेन हकारस्य विकल्पेन घकारादेशः भवति। विकल्पेन विकल्पेन घकारादेशः भवति पक्षे हकारः अपि ढकारः अपि भवति होढः इत्यनेन परन्तु एतेन विकल्पेन घकारादेशः भवति। घकारः जातश्चेत् मित्रधृघ् इति जातम्। ततः अत्र भष् भावः भवति। सूत्रं तत्रैव पठिष्यते पठ्यते शब्दाधिकारे एकाचो बशो भष् झषन्तस्य स्थोः तेन दकारस्य धकारः इति भष् भावः इत्युच्यते। नाम दकारस्य धकारः भवति का स्थितिः जाता मित्र धृघ इति जातम्। तदनन्तरं झलाञ्जषन्ते तेन जष्टुं भवति घकारस्य गकारः जायते वावसाने इत्यनेन विकल्पेन चर्त्वं भवति मित्रधृक् मित्रधृग् रूपद्वयं सिद्धं भवति। नाम मित्रे यः द्वेषभावं स्थापयति मित्रं द्वेष्टि यः सः एवं भवति। मन्ये स्पष्टः स्यात्।
आम् आं महोदय। अग्रिमम् अस्ति प्रधृक्। प्र उपसर्ग पश्यन्तु। उपसर्गेऽपि अनुपसर्गेऽपि अनुपसर्गेऽपि उपसर्गेऽपि एवम् उदाहरणानि यच्छन्नस्ति एषः। तत्र प्र उपसर्गपूर्वक द्रुह धातोः सर्वापि प्रक्रिया पूर्वदेव भवति, नास्ति कोऽपि विशेषः। अनुपसर्गे कुत्र अस्ति? मित्रधृक् अपि च तद् अपि न लभ्यते अत्र। अपि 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 अधु उपसर्गे अपि, तर्हि उपसर्गे अपि नाम अपि। अपि द्वारा तर्हि कः अर्थः लब्धः नाम अनुपसर्गे अपि इति भावः। उपसर्गे अपि हा, अनुपसर्गे। परन्तु अनुपसर्गे तु उपपदम् अस्ति किल महोदय? उपपदम् अस्ति किल तत्र? हा, तत्र उपपदं भवति। हा, अनुपसर्गे नो चेत् उपपदे इति वक्तुं शक्नुमः किल हा, तत्र? तर्हि उपपदम् अनुपसर्गः एव भवति खलु। ओ एवं वा, अस्तु। उपपदम् अपि अनुपसर्गः भवति। द्वादश न द्वाविंशति उपसर्गाः आम् आम् सर्गां विहाय। अस्तु आम् आम् आम्, तथा। अस्तु। हा, तर्हि सत् सु द्विष द्रुह अग्रिमः धातुः अस्ति सूत्रे दुह। तस्य उदाहरणम् अनुपसर्गे गोधुक्, उपसर्गे प्रधुक्। दुह प्रपूरणे प्रसिद्धः धातुः अस्ति। गां दोग्धि यः सः गोधुक् भवति। गां दोग्धि इति विग्रहः भवति। गो अं दुः इति स्थिते सत्सु द्रुः इत्यादिना कुप् प्रत्ययः भवति। अत्रापि अत्र तु विशेषः भवति दादेर्धातोर्घः। अनेन सूत्रेण हकारस्य घकारः भवति। गो दुघ् इति जायते। एकाचो बशो बश जशन्तस्य दो इत्यनेन पूर्वदेव घकारः भवति। भष्भावः भवति। ह- दकारस्य धकारः भवति। गोधुग् तदनन्तरं जष्ट्वं विकल्पेन चर्त्वं गोधुक् गोधुग् इति रूपद्वयं प्रथमाविभक्तेः एकवचने लभ्यते। एवमेव प्रकर्षेण दोग्धि इति प्रधुक् इति रूपमपि ज्ञातव्यम्। नाम सम्यक्तया यः दोहनं जानाति करोति वा सः जानाति इति न वक्तव्यं, करोति यः सः, यतः कर्तरि क्वित् खलु, सः प्रधुक् भवति। सम्यक्। सूत्रे अग्रिमः धातुः अस्ति युज्। तस्य तत्सम्बद्धम् उदाहरणं भवति अश्वयुक् इति। तत्र युज् धातुः समाध्यर्थे, योजनार्थे। अश्वं युनक्ति, युनक्ति युङ्क्तः युञ्जन्ति एवं रूपाणि भवन्ति खलु परस्मैपदे। अश्वं युनक्ति इति अर्थे अश्व उपपदे, कर्मण्युपपदे युज् धातोः क्विप् प्रत्ययः भवति। अश्वयुज्। चोः कुः इत्यनेन जकारस्य कुत्वं भवति। गकारः वावसाने इत्यनेन विकल्पेन चर्त्वम् अश्वयुक् अश्वयुग् न। शकटे रथे रथादिषु अश्वम् आनीय योजयति तं युनक्ति। इदानीं रथः वोढव्यः नेतव्यः इति कृत्वा तर्हि यः सैनिकः अथवा यः कोऽपि जनः अश्वं युनक्ति सः अश्वयुक् भवति। उपसर्गे प्रयुक्, प्रकर्षेण युनक्ति प्रयुक्, एवं विग्रहः अत्र ज्ञातव्यः। स्पष्टम्। अग्रिमः धातुः भवति विद्। सम्यक्। विद् धातुः बहुषु अर्थेषु भवति। ज्ञानार्थकः, विचारणार्थकः, सत्तार्थकः। अतः यः कोऽपि अत्र स्वीकर्तुं शक्यते। वेदवित्, वेदान् वेत्ति नाम वेदान् यः जानाति। वेद इति उपपदे, कर्मण्युपपदे विद् धातुः क्विपि तदेव वावसाने इति विकल्पेन चर्त्वे वेदवित् वेदविद् इति रूपद्वयं सिद्धं भवति। वेदवित् वेदविदौ वेदविदः एवं रूपाणि भवन्ति। उपसर्गे उपसर्गत्वेपि उक्तं निवित् इत्यादि। हम्म? नि उपसर्गपूर्वक वित् धातु निवि निःशेषतया वेत्ति नाम तत्र निषेधेन न भवति वा महोदय? किमिति। निवित् इति निषेधं न करोति वा? न न न, नि एतस्य निषेधः इति अर्थः नास्ति खलु।
आम् तत्तु शिध नी उपसर्गः यदा शिधतः तु न योज्यते तदा एव निषेधार्थः। नी एतस्य तु अन्यविधः बहवः यथा निःशेषः, न समग्रता, कार्त्स्न्यं, सम्पूर्णता इत्यर्थे नी अन्येपि अर्थाः भवितुमर्हन्ति। तदर्थम् अव्ययकोशमपि द्रष्टुं शक्नुमः, अन्ये के अर्थाः भवन्ति। एवं खलु। क्वचित् धातोः एव अर्थम् उपसरति उपसर्गः, अस्तु। यथा निवारयति, वारयति, एतेनापि सः अर्थः लभ्यते। सत्यम्। कदाचित् धातोः अर्थमपि पोषयति। सिद्धधातोः योजितश्चेत् निषेधार्थः तदा भवत्येव। एवं खलु। आम् आम् समीचीनम्। विद धातोः अनन्तरं भिद् धातुः अस्ति, तस्य उदाहरणं न दत्तं। भिदः न दत्तं, छिदः न दत्तं। तदनन्तरं जि धातोः न दत्तं, साक्षात् नी धातोः एव चर्चा कृता। अवशिष्टानि उदाहरणानि व्याख्याता कथयन् अस्ति अत्र, पश्यन्तु। इत्यादि इति। तर्हि अग्रिमः धातुसूत्रे अस्ति भिद् अनन्तरं भिद्। काष्ठभित्, काष्ठं भिनत्ति इति काष्ठभित् किमपि नास्ति, कुपि सति चर्तुं विकल्पेन भवति तावदेव। भिदिर्विदारणे इति धातुः तत्र भवति। सम्यक्। एवमेव छिद्, छिद् धातुः अस्ति अग्रिमः रज्जुच्छित्, रज्जुं छिनत्ति, छिद्रद्वैधीकरणे नाम रज्ज्वाः भागद्वयं करोति, छिनत्ति, सः रज्जुच्छित् भवति। अन्यदपि उपपदं स्वीकर्तुं शक्यते, काष्ठरज्जु इत्यादिकमेव अपेक्षितमिति नास्ति। ततः जी धातुः अस्ति जयार्थकः। शत्रुजित्, शत्रून् जयति, शत्रुजित्। तत्र शत्रु उपपद्ये जी धातोः क्विपि ह्रस्वस्य प्रतिकृति तुक् इत्यनेन तुगागमः भवति। शत्रुजित् इति रूपं सिद्धं भवति। सम्यक्। ततः आम् नी धातोः उदाहरणमपि ददाति। सेनानीः नाम सेनां नयति यः सः सेनानीः। तर्हि सेना उपपदे सति नी धातुः क्विप्, क्विपः सर्वलोपः णीय प्रापणे भवति। णोनः इत्यादिकं भवन्तः जानन्ति एव, णकारस्य नकारादेशात्। अतः सेनानीः, सेनानी एतस्मात् क्विपि सर्वलोपे विभक्तिकार्ये कृते सेनानीः इति रूपं सिद्धं भवति। राजधातुसम्बद्धम् उदाहरणं दत्तं विराट्। वि उपसर्गपूर्वकात् राजधातोः क्विप् भवति। ततः विराज इति जायते, क्विपः सर्वलोपत्वात्। व्रश्च भ्रशश्च सृजिमृज यजभ्राज छशांशः इत्यनेन जकारस्य षकारः विराश्, जष्ट्वेन जकारस्य डकारः जलां जषोन्ते इत्यनेन विराड्, वावसाने इत्यनेन विकल्पेन चर्तं कृत्वा विराट् विराड् इति रूपं द्वयं सिद्धं भवति। एतानि उदाहरणानि दृष्टानि। नी विषये कश्चन विशेषः ग्रन्थकारेण उच्यमानः वर्तते, अणत्वसम्बद्धः विशेषः। यद्यपि सेनानीः इति उदाहरणं व्याख्यायां दृष्टम्, अत्र अग्रणीः अग्रे नयति अथवा अग्रं नयति सः अग्रणीः, ग्रामं नयति सः ग्रामणीः, अग्रे नयति अग्रणीः इत्यपि भवितुमर्हति सप्तम्यन्ते उपपदे। यथा कर्मणि इति तु निवृत्तमित्युक्तं खलु। तर्हि अग्र उपपदात् ग्राम उपपदाच्च नी धातोः क्विपि सर्वलोपे अग्रनी ग्रामनी इति रूपद्वयम् इति स्थितिः लभ्यते। तत्र असमानपदत्वात् नाम अग्र इति भिन्नं पदमस्ति, नी इति भिन्नं पदमस्ति, ग्राम इति भिन्नं पदमस्ति, नी इति भिन्नं पदमस्ति। असमानपदत्वात् अट्कुप्वाङ्मं व्यवायेपि इत्यनेन नकारस्य णत्वं प्राप्तं नैव भवति। एवं खलु। अतः णत्वार्थमत्र वार्तिकम् उच्यते।
अग्रग्रामाभ्यां नयते रणो वाच्यः इति। नाम अग्र ग्राम इति आभ्यां द्वाभ्यां परतः यः नी धातुः तस्य नकारस्य णकारः वक्तव्यः यदि निमित्तं पूर्वपदे भवति। नकारस्य णत्वं कर्तुं निमित्तं रेफः पूर्वपदे अस्ति, अग्र इत्यत्र अस्ति। ग्राम इत्यत्रापि ग्राम इति पदे निमित्तम् अस्ति रेफः। नकारः तु उत्तरपदे अस्ति, अतः परन्तु णत्वम् अत्र अपेक्षितम्। अतः अट्कुप्वाङ्मनम् इत्यादिना अप्राप्तं णत्वम् एतेन वार्तिकेन अत्र विधीयते। अग्रणीः ग्रामणीः इति उदाहरणद्वयमत्र साध्यते। स्पष्टं वा मन्यः? आं महोदय, स्पष्टमस्ति। तर्हि अद्य एतावत् पर्याप्तम्। आम् आम्, समीचीनं, सम्यक् अस्ति। तर्हि भजोणिः इत्यतः अग्रिमकक्षायां पठिष्यामि। मङ्गलाचरणं कुर्मः। ॐ विश्वानि देव सवितर्दुरितानि परासु वा यद्भद्रं तन्न आसु वा। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। श्रौत्रार्हन्ति चणैर्पुण्यैर्महर्षिभिरहर्दिवम् तोष्टूयमानोऽप्यगुणो विभुर्जयतेतराम्। पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। नमः पाणिनिकात्यायनपतञ्जलिभ्यः शब्दविद्यासम्प्रदायकर्तृभ्यो नमः ऋषिभ्यो मुनिभ्यो गुरुभ्यश्च नमो नमः। मन्यः एवञ्च अस्माकं क्रमे वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य कृदन्तप्रकरणस्य अष्टापञ्चाशः पाठः अथवा अष्टपञ्चाशत्तमः पाठः सम्पन्नताङ्गतः। अग्रिमे पाठे अग्रिमं विषयमादाय पुनरुपस्थिताः भविष्यामः। तावता नमः सर्वेभ्यः भवद्भ्यः श्रोतृभ्यः।